ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अपत्याधिकारप्रकरणस्यास्य तत्र अस्माकं क्रमे 36 पाठः प्रवृत्तः। अस्मिन् 36 पाठे सर्वादौ अस्माभिः सूत्रं पठितं गोत्रस्त्रियाहरण च। तस्य सूत्रस्य वस्तुतः अवशिष्टः विचारः अत्र अस्माभिः चर्चितः। तत्र नाम गार्गः गार्गिकः इति अनयोः उदाहरणयोः रूपसिद्धिवेलायां तत्र पुंवदभावसन्दर्भे कश्चन पूर्वपक्षः प्रतिपक्षश्च अस्माभिः तत्र दृष्टः। व्याख्यात्रा उक्तानि तत्र प्रत्युदाहरणानि अपि दृष्टानि। ततः परं सूत्रं पठितम् अस्माभिः वृद्धाठक् सौवीरेषु बहुलम् इति। तत्र सुवीरदेशोद्भवाः सौवीराः भवन्ति, अपि च वृद्धात् सौवीरगोत्रात् यूनि बहुलं ठक् स्यात् कुत्सायां गम्यमानायाम् इति अर्थः अस्माभिः तत्र दृष्टः। ततश्च सूत्रं पठितम् अस्माभिः नैव गतसूत्रस्य उदाहरणं साधितम् अस्माभिः। तत्र भागवित्तिकः इति एकम् उदाहरणं, द्वितीयम् उदाहरणं भागवित्तायनः इति च। तदनन्तरं सूत्रम् अस्माभिः पठितं फेष्छ च इति। तस्य अर्थः फियन्तात् सौवीरगोत्रात् अपत्ये छः प्रत्ययः ठक् च भवति। तत्र उदाहरणं यामुन्दायनीयः नैव सत्यम् एतदेव यामुन्दायनीयः पक्षे यामुन्दायनिकः नाम छप्रत्यये पक्षे यामुन्दायनीयः इति फियन्तात् भवति। पुनः फियन्तात् ठक् प्रत्यये पक्षे यामुन्दायनिकः इति उदाहरणं भवति इति अस्माभिः तत्र पठितम्। ततः परम् अग्रिमं सूत्रम् अस्माभिः पठितं भाण्डाहृतिमिताभ्यां णभियम् इति। तत्र नाम भाण्डाहृति इत्यस्मात् शब्दात् मेमत इत्यस्मात् शब्दात् च णप्रत्ययः भीं च प्रत्ययः भवति इति। तत्र भाण्डाहृतायनिः भाण्डाहृतः इति णप्रत्यये पक्षे रूपं साधितं, भाण्डाहृतायनिः इति भीयप्रत्ययपक्षे रूपं साधितम्। एवमेव मैमतः इति णप्रत्यये पक्षे रूपं साधितं, भीयप्रत्ययपक्षे च मैमतायनिः इति रूपं च तत्र अस्माभिः साधितम्। तत्र एतत् सूत्रविषये विशेषः च कश्चन अस्माभिः पठितः। नाम अत्र याभ्यां शब्दाभ्यां प्रत्ययविधानं कर्तव्यं तौ अपि शब्दौ द्वौ एव स्तः, अपि च ययोः प्रत्यययोः विधानं कर्तव्यं तौ प्रत्ययौ अपि द्वौ एव स्तः। तथापि तत्र यथासङ्ख्यम् इति नियमः न प्रवर्तते। तत्र मूले एव उक्तं यत् अल्पाच्तरस्य परनिपाताल्लिङ्गात् न भवति इति वृत्तिकारे वृत्तिकृता उक्तं वर्तते। भाष्ये तु यथासङ्ख्यनियमः एव अत्र आश्रितः वर्तते इति काचित् विशिष्टा व्यवस्था अस्माभिः अत्र दृष्टा। ये तावन्ति सूत्राणि गतपाठे अस्माभिः पठितानि। व्याख्यायाः गतपाठे व्याख्यायाम् अन्तिमा पङ्क्तिः इत्थम् आसीत्
व्याख्यायाः अन्तिमा पङ्क्तिः इत्थमासीत्। मिमतशब्दे सौवीरगोत्रादिति न सम्बध्यते व्याख्यानात् गोत्रत्वाभावादिति भावः इति। एतावन्तः विचाराः गतपाठे सम्पन्नाः। अयञ्च आसीत् अस्माकं 36 पाठः। अधुना 37 पाठः अस्य तद्धितप्रकरणस्य भवति आरब्धः। तद्धितेऽपि अपत्याधिकारप्रकरणस्य अयं 37 पाठः आरब्धः भवति। अस्मिन् 37 पाठे वयं तत्र अग्रिमं सूत्रं पठन्तः स्मः। कुर्वादिभ्योऽण्यः इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे 2 पदे स्तः कुर्वादिभ्यः पञ्चमी विभक्तेः बहुवचनान्तं भवति। अण्यः अण्यः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। प्रकृते विग्रहः नाम कुर्वादिभ्यः इत्यस्य विग्रहः इत्थं क्रियते। कुरुः आदिः येषां ते कुर्वादयः इति। एवं खलु? तर्हि निश्चयेन अत्र एतादृशविग्रहश्रवणेन अस्माकम् इदं ज्ञातं भवति यत् अत्र कश्चन गणः विवक्षितः वर्तते सूत्रकारस्य। अतः सूत्रकारेण तत्र रचितः गणपाठः अस्माभिः अवलोक्यते। तत्र अस्मत्परम्परानुसारं गणपाठे विद्यमानानां शब्दानां सकृत्पाठः क्रियते। अहं पठामि, भवन्तः अपि गणपाठं पश्यन्तः शृण्वन्तु अथवा पठन्तु अथवा अनुवदन्तु। कुरु, गर्गर, मङ्गुष, अजमार, रथकार, वावदूक, सम्राजः क्षत्रिये इति एकं गणसूत्रं स्यात्। कवि, मति, विमति, कपिञ्जलादि, वाक्, वामरथ, पितृमत्, इन्द्रजाली, एजि, वातकी, दामोष्णीषि, गणकारी, कैशोरी, कुट, शलाका, शालाका इत्यपि अस्ति, शलाका इत्यपि अस्ति, मुर, पुर, एरक, शुभ्र, अभ्र, दर्भ, केशिनी, वेनाच्छन्दसि इति गणसूत्रं स्यात्। ततः शूर्पणाय, श्यावनाय, श्यावरथ, शावपुत्र, सत्यङ्कार, वडभीकार, पथिकार, मूढ, शकन्धु, शङ्कु, शाक, शालिन्, शालीन, कर्तृ, हर्तृ, इन, पिण्डि, तक्षन्। तत्र ताक्ष्ण्यः इति रूपं साधितमासीत्, स्मरेयुः भवन्तः। अतः तक्षन् इति शब्दः अपि अस्ति अत्र। अग्रे वामरथस्य, अग्रे कण्वादिवत् स्वरवर्जम् इत्यपि तत्र अन्ते एकं वाक्यम् इव अपि अस्ति। भवतु। एते शब्दाः कुर्वादिगणे पठ्यन्ते। तत्र आद्यः एव शब्दः कुरु इति अस्ति। व्याख्याता किं कथयति तत् पश्यामः। अपत्ये इति मूले किमुक्तं तावदेव। किम् अपत्ये कथयति शेषपूर्णमिदम्, अर्थात्
शेषपूर्णेन सूत्रं व्याख्यातं वर्तते। नाम कुर्वादिगणे पठितेभ्यः शब्देभ्यः अपत्यार्थे ण्य इति प्रत्ययः भवतीत्यर्थः। सम्यक्। ततः सौवीरेष्विति निवृत्तम्। नाम पूर्वं यत् सूत्रम् अस्माभिः पठितं, वृद्धाठक् सौवीरेषु बहुलं, नाम सूत्रद्वयात् पूर्वं ततः सौवीरेषु अत्र न लभ्यते, तस्य निवृत्तिः अभूत्। कुतः? व्याख्यानात्। अत्र तस्य अनुवर्तनं नापेक्षितं लक्ष्यानुरोधेन, अतः उदाह्रियते। किं? मूले पश्यन्तु। कौरव्याः ब्राह्मणाः इति तत्र यलोपविधानमस्ति शाकल्यमतेन, अतः विसर्गः न श्रूयते। कौरव्या ब्राह्मणा इति श्रूयते। वस्तुतः किमस्ति? कौरव्याः ब्राह्मणाः इत्येव वस्तुतः वर्तते। समीचीनं। ततः व्याख्याता साधयति। कुरुर्नाम कश्चिद् ब्राह्मणः इति। एवं किल? सः कश्चन ब्राह्मणः वर्तते, तस्य अपत्यानि इति विग्रहः। तर्हि अस्मिन् विग्रहे कः प्रत्ययः? कुरु ण्य। वस्तुतः कुरु ङस् इति सुबन्तात् ण्यप्रत्ययः। सिद्धान्तः एषः पठितः अस्ति अस्माभिः। सुबन्तादेव तद्धितोत्पत्तिः इति पूर्वं श्रुतं वर्तते। अतः कुरु ण्य। अग्रे कथयति, ण्यप्रत्यये ओर्गुणे अवादेशः आदिवृद्धिः। तर्हि का स्थितिः जायते? कुरु ण्य। ण्यस्य य अवशिष्यते। कुरु य। ओर्गुणः इत्यनेन कुरु इत्यत्र रेफात् परतः यः उकारः तस्य गुणः भवति। कुरो य। अवादेशः केन? वान्तो यि प्रत्यये इति सन्धिप्रकरणे सूत्रं पठितं खलु, तेन। यतः यकारादिः प्रत्ययः परतः वर्तते, अतः आदिवृद्धिरपि कर्तव्या खलु। अग्रे कथेन अस्ति आदिवृद्धिः। अतः कौरव्या मेलनेन कौरव्यः इति रूपस्य सिद्धिः भवति। बहुवचने कौरव्याः इति सिद्ध्यति। सम्यक्। अग्रे उच्यते, यस्तु कुरुनादिभ्योऽण्यः इति ण्यो वक्ष्यते। एकं सूत्रमग्रे इतोपि अस्ति, कुरुनादिभ्योऽण्यः। ण्यप्रत्ययविधायकं सूत्रमेकं पूर्वं पठितमासीत्। साधारणप्रत्ययपठनवेलायां स्मरेयुः भवन्तः। दित्यपत्युत्तरपदाण्यः इत्यत्र खलु पठितमासीत्। अतः अत्रापि तेन ण्यप्रत्ययः विधीयते। कुर्वादिभ्योऽण्यः इत्यनेन ण्यप्रत्ययः विधीयते। एकम् अन्यत् सूत्रं वर्तते, कुरुनादिभ्योऽण्यः, तेनापि ण्यप्रत्ययः विधीयते। तद्विषये कथयति अधुना। नाम कुर्वादिभ्योऽण्यः कुरुनादिभ्योऽण्यः इति सूत्रद्वयस्य तत्र भेदः अस्ति। अस्तु, किं कथयति इति ण्यो वक्ष्यते। तस्य तद्राजत्वात् बहुषु लुकि कुरवः क्षत्रियाः इति भवति। तत्रापि कुरुशब्दः पठितः, परन्तु तत्रापि ण्यप्रत्ययः पत्यार्थे, परन्तु सः ण्यः तद्राजसंज्ञकः। अतः बहुवचने तत्र लुक् भवति। अतः कुरवः क्षत्रियाः। आम्, तद्राजसंज्ञा च केषां? तत्तु सर्वमपि तद्राजसम्बद्धं प्रकरणम् अग्रे ज्ञास्यते अस्माभिः। अतः सः प्रत्ययः बहुवचने लुकं प्राप्नोति। अयं ण्यप्रत्ययः बहुवचने लुकं न प्राप्नोति। तत्र क्षत्रियादिविषयोऽपि वर्तते, सः विषयः अग्रे स्पष्टीभविष्यति। अतः उदाहरणेषु अपि कश्चन अर्थभेदः भवति। सम्यक्। कथयति अग्रे, एतत् सूचनार्थमेव ग्रन्थकारः अपि चतुरः।
सः एतत् सूचनार्थमेव तत्र बहुवचनं ब्राह्मणाः इति विशेष्यं चोदाहृतं। ब्राह्मणाः इति कुतः एकवचने अपि उदाहर्तुं शक्नोति स्म खलु। कौरव्यः ब्राह्मणः, परन्तु विशेषेण तत्र बहुवचने एव उदाहरणं प्रदत्तवान्, नैव कौरव्याः ब्राह्मणाः इति। अग्रे कुरुणादिभ्योऽण्यः इत्यनेन यः ण्यप्रत्ययः सः किमर्थः, अथवा तेनैव कौरव्येति रूपं सिद्ध्यति इति शङ्का भवतां यथा न स्यात्, तदर्थं तत्र बहुवचने व्यत्यासो भवति भोः। बहुवचने तत्र कौरव्याः इति एव बहुवचने तद्राजसंज्ञकस्य अणिप्रत्ययस्य लुकि सति कुरवः क्षत्रियाः इति भवति। तद्राजसंज्ञा भिन्नस्य अस्य कुर्वादिभ्योऽण्यः इत्यनेन विहितस्य अणिप्रत्ययस्य तु तत्र लुक् न भवति बहुवचने। अतः अयम् एतद्भेदज्ञापनाय महता चातुर्येण तत्र बहुवचने उदाहरणं दत्तवान् इति। समीचीनम्। अन्यदुदाहरणं वर्तते, वावदूक्याः। पश्यन्तु, अस्माभिः गणपाठे वावदूक इति शब्दः कश्चन पठितः। तत्र कथयति, वावदूकस्य अपत्यानि इति विग्रहः। वावदूकः नाम यः बहु भाषते, वाचाल इव भवति। अमरकोशे एषः शब्दः व्याख्यातः। अस्माभिः च यङ्लुगन्तप्रकरणपठनानन्तरम् अस्य शब्दस्य रूपसिद्धिः ज्ञातुं शक्यते। सद्यः अत्र साक्षात् वावदूक इति शब्दम् अवगच्छन्तु। यः तत्र वाग्व्यवहारादिषु चतुरः भवति, अथवा अधिकं यः ब्रूते, तादृशः कश्चन अर्थः अस्ति। विशेषाय तु अमरकोशः द्रष्टव्यः भवतु। तादृशस्य वावदूकस्य अपत्यानि इति विग्रहः भवति। अस्मिन् विग्रहे बहुवचने ण्यप्रत्ययः भवति। वावदूक ण्य पर्जन्यवल्लक्षणप्रवृत्त्या वृद्धि आवर्णः आरूपमेव प्राप्नोति, आद्यः वृद्धिवर्णः अथवा आद्यः स्वरः। अतः वावदूक य भत्वात् ककारोत्तरवर्तिनः अकारस्य लोपः। वावदूक य वावदूक्य इति अकारान्तः शब्दः सिद्धः भवति। तस्य बहुवचने, प्रथमाविभक्तेः बहुवचने वावदूक्याः इति रूपं भवति। एवञ्च वावदूक्यः, वावदूक्यौ, वावदूक्याः इत्येवं रूपाणि अत्र भवन्ति इत्यर्थः। सम्यक् इति अस्य प्रयोगस्य विशेषः। इदानीम् अग्रे अत्र गणसूत्रमेकं पठितमासीत्। वावदूक इति शब्दानन्तरमेव गणपाठे गणसूत्रं पठितमासीत्। किं? सम्राजः क्षत्रिये इति। कथयति, कुर्वादिगणसूत्रं नाम कुर्वादिगणे इदं गणसूत्रं पठितम् इत्यर्थः। अग्रे कथयति, अपत्ये इति शेषः। नाम सम्राज् इत्यस्मात् शब्दात् सम्राज् इति जकारान्तः शब्दः अपत्यार्थे ण्यप्रत्ययः भविष्यति, परन्तु तत्र क्षत्रियापत्यार्थे गम्यमाने एव, नान्यथा। कथयति अग्रे, अर्थं कथयति अस्य गणसूत्रस्य। क्षत्रिये एव नियमार्थम् इदं, नाम क्षत्रियार्थे गम्यमाने एव सम्राज् इति जकारान्तात् शब्दात् ण्यप्रत्ययः भवतु। तदर्थं नाम एतादृशनियमार्थं प्रकृते
इदं गणसूत्रम् अत्र उक्तं वर्तते इत्यर्थः। तर्हि सम्राजः अपत्यम् इति विग्रहः करिष्यते। सम्राज् इति शब्दस्य षष्ठीविभक्तेः एकवचने सम्राजः। सम्राज् ङस् इत्यस्मात् ण्यप्रत्ययः प्रातिसंज्ञाद्वारा प्रातिसंज्ञानन्तरं सुब्लुक् सम्राज ण्य इत्यवस्थायाम् आदिवृद्धिः साम्राज य मेलनेन साम्राज्य सुप्रत्ययः सस्य रूपे विसर्गे सति साम्राज्यः। अतः सम्राजः अपत्यं साम्राज्यः एवं वर्तते। साम्राज्यं यद् उच्यते तत्र तस्येदम् इत्यस्मिन् अर्थे प्रत्ययस्य विधानं ज्ञातव्यं भवतु। तस्य चर्चा कदाचित् अग्रे भवेत्, तदग्रे एव द्रक्ष्यामः। सद्यः तु अत्र अपत्यार्थः क्षत्रियत्वे गम्यमाने अस्माभिः अवगन्तव्यः। समीचीनम्। उपरि कथित मूले कथित साम्राजो अन्यः नाम यत्र सम्राजशब्दात् अण् एव भवति तस्य तु भिन्नः अर्थः इत्यर्थः। तत्र कथयति, व्याख्याता कथयति, साम्राजः शूद्रादौ उत्पन्नः इत्यर्थः। तत्र सकारात् नाम अत्र मम टीकायां मम प्रकाशने तत्र सम्राजः इति जातम् अस्ति। वस्तुतः तत् शुद्धं कुर्वन्तु, तत्र आकारमपि योजयन्तु। साम्राजः शूद्रादौ उत्पन्नः एवं रीत्या तत्र अर्थं भवन्तः जानन्तु। तत्र अण् एव भवति, तत्र अण्यप्रत्ययः न भवति इत्यर्थः। नाम तत्र क्षत्रियार्थः नास्ति। तत्र परस्परं क्षत्रियेषु एव सः तदपत्यम् उत्पन्नं न भवति, परन्तु क्षत्रियशूद्रादिसंयोगेन अथवा शूद्रेषु एव उत्पन्नः यदि कश्चन वर्तते सः साम्राजः भवति। क्षत्रियादेव क्षत्रियायाम् उत्पन्नस्तु साम्राज्यः भवति इति तत्र भेदः। समीचीनम्। एवमेव गणस्थान् अन्यानपि शब्दान् दृष्ट्वा तत्र भवन्तः तेषामपि तत्र व्युत्पादनम् अथवा रूपसिद्धिं कर्तुं शक्नुवन्ति। यतः गर्गर इति शब्दः वर्तते अग्रिमः, अतः गार्गर्यः इति रूपं भविष्यति। मङ्गुष माङ्गुष्यः, अजमार आजमार्यः एतादृशानि रूपाणि अपि अस्माभिः ज्ञातव्यानि। सम्यक्। इति एतावान् एव विशेषः अत्र अस्मिन् सूत्रे वर्तते सद्यः। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं तत्र भवति सेनान्तलक्षणकारिभ्यश्च इति। सूत्रे द्वे पदे स्तः। सेनान्तलक्षणकारिभ्यः इति एकं पदं वर्तते। पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। अग्रिमं च इत्येव पदं, तच्च पदम् अव्ययपदं भवति। सम्यक्। तत्र सेनान्तश्च विग्रहः द्रष्टव्यः। आदौ सेनान्त इत्यस्यैव विग्रहः कर्तव्यः खलु। सेना अन्ते यस्य सः सेनान्तः। सेना अर्थात् स्वं रूपं शब्दस्य शब्दसंज्ञा। सेना इति शब्दः यस्य अन्ते सः सेनान्तः शब्दः। सम्यक्। अग्रे सेनान्तश्च लक्षणञ्च कारिश्च। सेनान्तलक्षणकारयः तेभ्यः सेनान्तलक्षणकारिभ्यः। एवं खलु। बहुव्रीहिगर्भ इतरेतरद्वन्द्वः अत्र वर्तते। बहुव्रीहि
बहुव्रीहि समासगर्भ इतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। समीचीनम्। अस्तु, अत्र किं किम् अनुवर्तते इति चेत् कुरुनादिभ्यो क्षन्तव्यः कुर्वादिभ्योऽण्यः इत्यस्मात् ण्यप्रत्ययस्य अनुवर्तनं भवति। ततः अस्माकं तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। ततः अग्रे उच्यते व्याख्यात्र एभ्य इति मूले पश्यन्तु किमुक्तम्। एभ्यः ण्यः एभ्यः केभ्यः इति स्पष्टतां कुर्वन् कथयति व्याख्याता सेनान्तलक्षणकारिभ्यः इति। नाम सेनान्तः यः शब्दः तस्मात् ण्यप्रत्ययः भवति। अपि च लक्षणयः शब्दः तस्मात् ण्यप्रत्ययः भवति। कारि च यः शब्दः तस्मादपि तत्र ण्यप्रत्ययः भवति, अथवा कार्यन्तात् ण्यप्रत्ययः इति उदाहरणे स्पष्टीभविष्यति। व्याख्याता कथयति अग्रे अकुर्वादित्वाद्वचनम्। तत्र कुर्वादिगणे एते न पठिताः, सेनान्ताः न पठिताः, लक्षणशब्दोऽपि न पठितः, कार्यन्ताः अपि तत्र न पठिताः इति कृत्वा इदं वचनं पृथक् कृतम्। समीचीनम्। अस्तु, तर्हि क्रमशः उदाहरणानि द्रष्टव्यानि वर्तन्ते। तत्र प्रथमम् उदाहरणं भवति तावत् सेनान्तं। सम्यक्। तत्र कथयति सेनान्तस्य उदाहरणं मूले किम् हारिषेण्यः। यद्यपि ततः पूर्वं हारिषेण्यः इत्यस्मिन् प्रयोगे षत्वविधायकं सूत्रं कथयति। किम् एति संज्ञायामगात् इति, यच्च सूत्रम् अस्माभिः पूर्वं पठितं वर्तते समासेषु। सम्यक्। अस्तु, हारिषेण्यः इत्यस्य रूपसिद्धिः कर्तव्या अस्ति अस्माभिः। तत्र कथं विग्रहः? हरिषेणस्य अपत्यं। तदेव व्याख्याता कथयति हरिषेणो नाम कश्चित्, कश्चन वर्तते, तस्य नाम हरिषेणः। हरयः सेनाः यस्य, अथवा हरयः एव सेनाः यस्य सः हरिषेणः। हरि इति शब्दस्य कपिः इत्यपि अर्थः भवति। सम्यक् भवतु। तर्हि हरिसेन इति लभ्यते आदौ बहुव्रीहिद्वारा। सम्यक्। तत्र षत्वम् एतेन सूत्रेण भवति। केन? एति संज्ञायामगात् सूत्रं पूर्वं पठितं वर्तते। अतः एतेन सूत्रेण तत्र सेना इत्यत्र यः सकारः वर्तते तस्य षत्वं भवति, अतः हरिषेण इति लभ्यते। समीचीनम्। अतः तत्र तस्य अपत्यम् इत्यस्मिन् अर्थे सेनान्तत्वात् हरिषेणशब्दः सेनान्तः वर्तते। सेन इति अन्ते अस्ति तस्य। बहुव्रीहौ अपि तत्र सेना इत्यस्य सेन इति कथं जातम् इति भवन्तः जानन्ति एव। तद् बहुव्रीहिप्रकरणे अस्माभिः विस्तरेण तादृशः बहवः प्रसङ्गाः पठिताः वर्तन्ते। नाम तस्य उपसर्जनह्रस्वत्वं कथं भवति इत्यादि सर्वं वयं ज्ञातवन्तः स्मः। अतः साक्षात् हरिषेण इति शब्दात् ण्यप्रत्ययः कर्तव्यः। व्याख्याता कथयति अग्रे एति संज्ञायामिति षत्वं तद्मूलेऽपि उक्तम्। तर्हि अस्तु, अत्र कश्चन विशिष्टः विचारः उक्तः अस्ति व्याख्यात्रा। पश्यन्तु, तस्य असिद्धत्वात्। कस्य असिद्धत्वात्? षत्वस्य।
कथयति सेनां तत्त्वान्यः इति। एवं खलु? नाम हरिषेण इत्यत्र षत्वं विहितं खलु। तर्हि षत्वं विहितं यदि तर्हि षत्वविधानानन्तरं हरिषेण इति शब्दः सेनान्तः नास्ति खलु। अयं तु अधुना शेणान्तः जातः। ण्यप्रत्ययः अपत्यार्थकः यदि कर्तव्यः तर्हि हरिसेन इत्यस्य सेनान्तत्वेन अपेक्षा वर्तते। तर्हि तत्र उच्यते भोः अत्र ण्यप्रत्ययस्य दृष्टौ षत्वविधायकं सूत्रम् एति संज्ञायामगात् इति असिद्धं। कुतः? पूर्वत्र सिद्धं त्रिपाद्यां तत् षत्वम्। अतः प्रकृते ण्यप्रत्ययस्य दृष्टौ शेणान्तत्वं कदापि भवितुं नार्हति। तस्य दृष्टौ तु सेनान्तत्वमेव भवति। अतः ण्यप्रत्ययं कर्तुं नास्ति क्लेशः। ण्यप्रत्ययः भवितुमेव अर्हति। अतः हरिषेण इत्यस्मात् धैर्येण ण्यप्रत्ययः विधीयताम्। तस्मात् अत्र हरिषेण इत्यस्मात् शब्दात् ण्यप्रत्ययः भवति। आदिवृद्धिः हारिषेण य, ण्य इत्यस्य य अवशिष्यते खलु। हारिषेण य, हारिषेण इत्यत्र णकारात् परतः यः अकारः तस्य लुक् भवति। हारिषेण य, हारिषेण्य। ततः सुप्रत्ययः सस्यऋत्विसर्गे सति हारिषेण्यः इति रूपं सिद्धं भवति। सम्यक्। एवञ्च एवं रीत्या सेनान्तस्य एकम् उदाहरणम् अस्माभिः अत्र दृष्टम्। वृत्तिग्रन्थं पश्यन्ति यदि तर्हि तत्र कारिषेण्यः इत्यपि उदाहरणं वर्तते। भवतु। अग्रे कथयति द्वितीयम् उदाहरणं लाक्षण्य इति। लाक्षण्यः इति उदाहरणं साधनीयम् अधुना इत्यर्थः। अतः तत्र कथयति लक्षणम् अस्य अस्ति इति लक्षणः अर्षाद्यच् नाम अर्षादिगणपाठत्वात् अत्र अच् प्रत्ययः मतुवर्थे अस्ति। अतः लक्षणः इति शब्दः सिद्ध्यति। यद्यपि लक्षणमिति तु नपुंसकलिङ्गे तस्य च अपत्यं भवितुं नार्हति। अतः यस्य लक्षणम् अस्ति सः लक्षणः अर्षाद्यत्वात् एवं खलु। तस्य अपत्यं कस्य लक्षणस्य अपत्यम् इति विग्रहः। तर्हि अण्यप्रत्ययः आदिवृद्धिः अलोपे सति लाक्षण्यः इति रूपं सिद्ध्यति। लाक्षण्यशब्दात् सुप्रत्यये सति इत्यर्थः। समीचीनम्। अग्रे कथयति कारिपदं व्याचष्टे इति। कथयति कारिः शिल्पी एवं खलु। तत्र शिल्पी इत्यस्यापि अर्थः ज्ञातव्यः। क्रियाकौशलं यस्य भवति सः शिल्पी भवति। शिल्पं नाम क्रियाकौशलं कस्याञ्चित् क्रियायाम् अथवा कस्मिंश्चित् कर्मणि यत् कौशलं भवति तत् शिल्पम् इत्युच्यते। तद् यस्य भवति सः शिल्पी भवति। समीचीनं। तस्यैव पर्यायः शब्दः भवति कारिः इति। कारिः इत्यस्य क्रिया इत्यपि अर्थः भवति। शिल्पी इत्यपि अर्थः कोशेषु दृश्यते। अत एव व्याख्याता अत्र शिल्पी कारिः इत्यस्य अर्थं कथयति शिल्पी इति।
किञ्च अयं शब्दः स्त्रीलिङ्गे अपि दृश्यते। कः? कारी इति। पुल्लिङ्गे अस्ति वा न वा एतदर्थम् अमरकोशादयः ग्रन्थाः अपि द्रष्टव्याः। समीचीनं। कथयति तस्मादिति। तस्मात् तान्तु वाय्यः इति। नाम अत्र साक्षात् कारी शब्दः अपेक्षितः इति नास्ति, परन्तु कारिविशेषवाची शब्दः अपेक्षितः। नाम शिल्पिवाचकः कश्चन शब्दः अत्र अपेक्षितः। तदेव व्याख्याता कथयति, पश्यन्तु। कारिविशेषवाचिनः ण्ये सति इत्यर्थः। नाम तस्मात् इत्यस्य अर्थः अयं क्रियमाणः वर्तते। मूले यत् उक्तं तस्मात्, कारि इत्यस्य शब्दस्य अर्थः शिल्पी। अतः कारिवाचकात् शब्दात् ऋणप्रत्ययः, न तु कारिशब्दात् ऋणप्रत्ययः इति। कुतः? व्याख्यानात्। तर्हि कारिवाचकः शब्दः अर्थात् शिल्पिवाचकः शब्दः कः? तन्तुवायः। तन्तुवायः कः भवति इति भवन्तः जानीयुः इति अहं भावयामि। कश्चन शिल्पी एव भवति, नाम तन्तूनां वयनं यः करोति, यथा वस्त्रादीनां निर्माणं यः करोति सः तन्तुवायः इत्युच्यते। तर्हि तत्र उच्यते, व्याख्यातारं पश्यन्तु। तन्तुवायस्य अपत्यम् इति विग्रहः। इत्यस्मिन् विग्रहे सति तन्तुवाय इत्यस्मात् शब्दात् ण्यप्रत्ययः, तस्य अपत्यम् इत्यस्मिन् अर्थे सेनान्तलक्षणकारिभ्यश्च यतः कारिशब्दः कारिवाचकः शब्दः अत्र तन्तुवाय इति वर्तते। अतः आदिवृद्धिः अलोपः तान्तुवाय मेलनेन तान्तुवायः इति रूपं तत्र सिद्धं भवति। समीचीनम्। न च अत्र हलोयमाम्यमिलोपः इत्यनेन यकारस्य लोपः शङ्क्यः, यतः अत्र हलः परः यं नास्ति। भवतु। इदानीम् अग्रे कथयति कौम्भकार्यः इति। तर्हि कारिवाचकः शब्दः वर्तते कः? कुम्भकारः। अतः कुम्भकारस्य अपत्यं पुमान् कौम्भकार्यः इति भवति। कौम्भकारः इति न भवति, कौम्भकार्यः इति भवति। अतः सेनान्तलक्षणकारिभ्यश्च इत्यनेन सूत्रेण कुम्भकार इत्यस्मात् शब्दात् तत्र ण्यप्रत्ययः भवति। आदिवृद्धिः कौम्भकारय, रेफोत्रवर्तिनः अकारस्य लोपः यस्य इति चैत्यनेन कौम्भकार्य कौम्भकार्य, सुप्रत्ययः सस्य ऋत्वविसर्गे सति कौम्भकार्यः इति रूपं भवति सिद्धम्। समीचीनम्। अग्रे कथयति व्याख्याता नापित्य इति। नापितस्य अपत्यम् इति विग्रहः तत्र प्रस्तूयते। एवं किल? अतः नापित कारिवाचकः शब्दः वर्तते नापितः अपि, यतः सोऽपि एकः प्रकारकः शिल्पी अस्ति। वयं क्षौरार्थं तस्य सविधे गच्छामः, एवं खलु? सोऽपि केशानां सज्जा अथवा सम्यक्तया कर्तनं व्यवस्थापूर्वकं सर्वस्तु कर्तुं न शक्नोति। सोऽपि एकः शिल्पविशेषः वर्तते। अतः नापितोऽपि एकः शिल्पी वर्तते। अतः कारिवाचकात् नापित इत्यस्मात् शब्दात् अपि अपत्यार्थे ण्यप्रत्ययः भवति। अतः कथयति नापितस्यापत्यम् इति विग्रहः व्याख्याता कथयति। नाम एवं विग्रहे कृते ततः ण्यप्रत्ययः भवति। नापित य पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः। कुतः? यतः आदौ एव तत्र आदौ
आद्यः स्वरः आ इत्येव अस्ति। अतः नापित य। तकारोत्तरवर्तिनः अकारस्य लोपः नापित् य नापित्य सुप्रत्ययः सस्य ऋत्विसर्गे सति नापित्यः इति रूपं सिद्ध्यति इत्यर्थः। समीचीनं। वृत्तौ अपि वृत्तिग्रन्थे अपि एते एव इमानि एव उदाहरणानि वर्तन्ते। सम्यक्। एवञ्च एतावान् विशेषः सेनान्तलक्षणकारिभ्यश्च इति सूत्रे वर्तते। इदानीं वयम् अत्र अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति उदीचामिङ्। सूत्रे द्वे पदे स्तः। उदीचाम् इति एकम्, इय इति अपरम्। उदीचाम् इति षष्ठीविभक्तेः बहुवचनान्तं रूपं भवति। इय इति प्रथमाविभक्तेः एकवचनान्तमेव रूपं भवति। समीचीनम्। प्रकृते सेनान्तलक्षणकारिभ्यश्च इत्यस्मात् सूत्रात् सेनान्तलक्षणकारिभ्यः इति सर्वमपि अनुवर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतत् सर्वमपि अत्र अनुवर्तते। इदानीं सूत्रार्थः कर्तव्यः, तदर्थमादौ व्याख्याता द्रष्टव्यः, ततः मूलं प्रति आगन्तव्यम्। कथयति सेनान्तलक्षणकारिभ्यः इय स्यात्। नाम इय इति प्रत्ययः भवति। तेभ्यः एव शब्देभ्यः ये शब्दाः गतसूत्रे चर्चिताः। कथयति उदीचां मते इत्यर्थः। नाम औदिच्याः सन्ति ये आचार्याः तेषां मते, अथवा औदिच्यदेशीयाः ये वर्तन्ते तेषां मते इत्यर्थः। समीचीनम्। एवं तर्हि तेषां मते सेनान्तात् ण्यप्रत्ययः न, परन्तु इय इति प्रत्ययः। अतः हरिषेण इय आदिवृद्धिः हारिषेण इ भत्वात् अणकारोत्तरवर्तिनः अकारस्य लोपः हारिषेण इ हारिषेणि सुप्रत्ययः सस्य ऋत्विसर्गे सति हारिषेणिः इति रूपं सिद्धं भवति। समीचीनम्। एवमेव लक्षणशब्दात् पूर्वं तु अस्माभिः लाक्षण्यः इति साधितम्, अधुना लाक्षणिः इति साध्यते। तन्तुवायशब्दात् पूर्वं तु तान्तुवायः इति साधितं, यतः ण्यप्रत्ययः आसीत्। अत्र तु इयप्रत्ययः अस्ति, अतः तान्तुवायिः इति सिद्ध्यति। सम्यक्। यतः प्रत्ययभेदः। इय अत्र अस्ति। एवमेव पूर्वं कौम्भकार्यः इति साधितम्, अधुना तु कौम्भकारिः। अत्र इय इति प्रत्ययः भवति इति अस्माभिः ज्ञातव्यम्। समीचीनम्। तत्र कथयति अग्रे व्याख्याता कथयति अर्थम् उक्तवान्। ततः परं कथयति नापितात्तु परत्वात् भ्येवेति। कथयति मूले उक्तवान् खलु नापितात्तु परत्वात् भ्येव। एवं खलु तिकादिभ्यः भीम् इति अग्रे पठिष्यते। नाम व्याख्याता इतोपि स्पष्टं करोति विषयम्। उदीचां वृद्धात् इत्यनेन इति शेषः।
तत्र तिकादिभ्यः फिञ् इति न, उदीचां वृद्धादगोत्रात् इति एकं सूत्रमग्रे पठिष्यते, एवं खलु। तेन सूत्रेण प्रकृते उदीचां मते फिञ् प्रत्ययः एव भविष्यति, एवं खलु इति बुद्धौ स्थापनीयम्। नापितशब्दात् तत्र इञ इति प्राप्यमाणः आसीत् पक्षे, परन्तु अग्रे आगमिष्यति सूत्रम् उदीचां वृद्धादगोत्रात् इति प्रायः। अतः तेन सूत्रेण प्रकृते फिञ् एव भवति इति। परन्तु वस्तुतः आदौ उदीचां यद् व्याख्यात्रा यत् सूत्रमुच्यमानं वर्तते किल, तत् द्रष्टव्यमेकवारम्। उदीचां वृद्धादगोत्रात् तेन उच्यते वृद्धं यच्छब्दस्वरूपम् अगोत्रं तस्मात् अपत्ये फिञ् प्रत्ययः भवति इति। अचिरेण अग्रिमे एव पृष्ठे तत् सूत्रम् अस्माभिः पठिष्यते, उदीचां वृद्धादगोत्रात् इति। अथवा तिकादिगणे एषः शब्दः अस्ति वा इत्यपि अस्माभिः एकवारं तत्रापि अवधानं कर्तव्यं। यद्यपि व्याख्यातुः वचने वयं विश्वसीमः, तत्र क्लेशो नास्ति, परन्तु तिकादिगणं यदि अहं पश्यामि तर्हि तत्र मया नापित इति शब्दः न दृश्यते। अतः उदीचां गोत्रात् उदीचां किं सूत्रं वर्तते, उदीचां वृद्धादगोत्रात् इत्यनेन सूत्रेण एव तत्र फिञ् प्रत्ययः वक्ष्यते अग्रे। अतः परत्वात् स एव भवति इति अस्माभिः तत्र ज्ञातव्यं भवति। समीचीनम्। अतः नापितिः इति तु न भवति, अपि तु नापितायनिः इत्येव भविष्यति इत्येव प्रयोगः भवति। अतः नापितशब्दात् उदीचां मते ण्यप्रत्ययः अपि न भवति, यश्च गतसूत्रेण कृतः नापित्यः ञ अपि न भवति, परन्तु वक्ष्यमाणेन सूत्रेण इञ इति प्रत्ययः फिञ् इति प्रत्ययः भवति। अतः फिञ् सति तु नापितशब्दात् फिञ् आयनादेशे सति आदिबुद्धौ सति अलोपे सति नापितायनिः इति रूपं भवति इत्यर्थः। समीचीनम् इति सूत्रगतः विचारः। अत्रैव वार्तिकम् एकं पठनीयम् अस्ति। पूर्वं तत्र अस्माभिः शपूर्वहन्धृतराज्ञामणि इति सूत्रपठनवेलायां तत्र उदाहरणप्रत्युदाहरणादिसमये ताक्षण्यः ताक्षणः इत्यादीनि उदाहरणानि यानि साधितानि तत्र विकल्पेन अथवा नाम ण्यप्रत्ययस्य अपि तत्र विधानं भवति, तस्य तत्सम्बद्धं वार्तिकम् इदानीं वयं पठिष्यामः। अतः वार्तिकमग्रे पठ्यते तक्षणोण उपसङ्ख्यानम् इति। तत्र उच्यते वार्तिकस्य पदच्छेदं तक्षणः। तक्षणः इति षष्ठीविभक्तेः पञ्चमीविभक्तेः एकवचनं। कस्य शब्दस्य? तक्षन् इत्यस्य शब्दस्य। अणः इति षष्ठीविभक्तेः एकवचनम्। उपसङ्ख्यानम् इति प्रथमाविभक्तेः एकवचनम्। किं कथयति व्याख्याता? उदीचां मते इति शेषः। नाम उदीचां मते तत्र तक्षन् इत्यस्मात् शब्दात् अपत्यार्थे अण् इति प्रत्ययः वक्तव्यः इत्यर्थः। तर्हि का स्थितिः? तक्षन् अग्रे कथयति मूले
शपूर्व इति अनोकारलोपः। नाम शपूर्वहनृद्राज्ञामणि इति। ततः अपि पूर्वम् अत्र अन् इत्यनेन प्रकृतिभावः कर्तव्यः। ततः अपि पूर्वं न स्तद्धिते इत्यनेन टिलोपप्राप्तिः दर्शनीया। कस्याम् अवस्थायां? तक्षन् अण् इत्यवस्थायां। परन्तु टिलोपः न भवति अन् इति सूत्रात् प्रकृतिभावे कृते। सम्यक्। परन्तु अस्य टिभागस्य यः अ इति अस्ति तस्य तु लोपः अपेक्षितः। स च लोपः अस्माभिः पूर्वं पठितं सूत्रं शपूर्वहन्धृतराज्ञामणि इति, तेन सूत्रेण सः टिलोपः भवति। अतः तक्ष आदिवृद्धिश्च ताक्ष न अ। सम्यक्। ताक्षनस् णत्वम् अटकुवाङ्नम् इत्यादिना ताक्ष्णस् सस्य वृत्तविसर्गे सति ताक्ष्णः इति रूपं सिद्धं भवति। कथयति? पक्षे ताक्षण्यः इति कथयति। नाम तत्र पक्षे आदौ ततः पूर्वं किम् उक्तवान् व्याख्याता? अणि प्रकृतिभावान् नटिलोपः अस्तु। अल्लोपस्तु शपूर्वहन्धृतराज्ञामणि इति वचनात् भवति इति ज्ञातम्। अग्रे पक्षे ताक्षण्यः इति कथयति? प्राचां मते कारित्वलक्षणो ण्य इत्यर्थः इति। एवं खलु? प्राचां मते सेनान्तलक्षणकारिभ्यश्च इति प्राचां मतानुसारम्। उदीचामय इति च अथवा तक्षणोणोपसङ्ख्यानम् इति च औदिच्यां मतानुसारम्। अतः प्राचां मते तु ण्यप्रत्ययः तु भवत्येव। अतः तत्र ण्यप्रत्ययः भविष्यति। अतः तक्षन् य कुतः कः सः कीदृशः सः ण्यः? कारित्वलक्षणः। यतः तक्षाकः भवति, तक्षाणौ तक्षाणः यः काष्ठसम्बद्धं शिल्पं करोति सः। अतः प्राचां मते अणप्रत्ययस्तु भविष्यत्येव इति। अतः तत्र तक्षन् य आदिवृद्धिः ताक्षन् य टिलोपः प्राप्तः भवति। परन्तु ये च अभावकर्मणोः इति प्रकृतिभावान् टिलोपः नाम प्रकृतिभावः एव भवति। अतः ताक्षन् य ताक्षण्य णत्वम् अट्कुपाङ्नम् इत्यनेन ताक्षण्य इति रूपं लभ्यते। ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति ताक्षण्यः इत्यस्य रूपस्य सिद्धिः तत्र जायते। सम्यक्। इति एतावान् विशेषः प्रकृते चर्चितस्य प्रकृते चर्चिते ण्यप्रपञ्चे अथवा ण्यप्रत्ययविषये वर्तते। कुरुणादिभ्यो ण्यः सेनान्तलक्षणकारिभ्यश्च उदीचामीय तक्षणोण उपसङ्ख्यानम् इति च। इदानीं वयम् अग्रिमं सूत्रं पठिष्यामः। अग्रिमं सूत्रं भवति तिकादिभ्यः भिः इति। सूत्रे द्वे पदे भवतः। प्रथमं पदं तिकादिभ्यः इति, द्वितीयं पदं भिः इति। तत्र विग्रहः इत्थं कर्तव्यः। तिकादिभ्यः इति पञ्चमी भवति खलु, भिः इति तु प्रथमा। कथं तिकादिभ्यः इत्यत्र विग्रहः? बहुव्रीः तत्र वर्तते। तिका आदिः येषां ते तिकादयः इति। तेभ्यः तिकादिभ्यः भिः इति प्रत्ययः भवति इत्यर्थः। सम्यक्। अतः तत्र विगृह्यते तिकस्य अपत्यं तैकायनिः। भवतु उदाहरणम् अपि द्रक्ष्यामः। आदौ व्याख्याता किं कथयति? इञोपवादः
सूत्रार्थः नोक्तः यतः स्फुटः वर्तते परन्तु अस्माभिः तावत् गणपाठे तिकादिगणे पठिताः शब्दाः नूनमेव तत्र वर्तन्ते पठनीयाः। तत्र उच्यते ते शब्दाः मया पठ्यन्ते। तिक, कितव, संज्ञाबालशिखा। संज्ञाबालशिखा इति समस्तपदमपि दृश्यते। पृथक् पृथक् एते त्रयः शब्दाः अस्मिन् गणे दृश्यन्ते। संज्ञा, बाल, शिखा, उरुस्, शाट्य, सैन्धव, यमुन्द, रूप्य, ग्राम्य, नील, अमित्र, गोकक्ष, कुरु, देवरथ, तैतिल, औरस, कौरव्य, भौरिकी, भौल्लिकी, चौपयत, चैटयत, शौकयत, क्षैतयत, वाजवत, चन्द्रमसु, शुभ, गंगा, वरेण्य, सुपामन्, आरब्ध, बाह्यक, स्वल्पक, वृष, लोमक, उदन्य, यज्ञ। एते शब्दाः तिकादिगणे पठिताः वर्तन्ते। तस्यापत्यं तद्धिताः समर्थानां प्रथमाद्वा ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। सम्यक् कथयति इयः अपवादः नाम अस्मिन् गणे प्रायशः अकारान्तान् शब्दान् एव अहं पठन् अस्मि, अतः तेभ्यः इयं प्राप्तः स्यात्। अतः तम् इयं प्रबाध्य एषः प्रत्ययः अत्र एषः पिञ्प्रत्ययः विधीयते इति। विशेषस्तु रूपसिद्धिवेलायां स्फुटः भविष्यति। तत्र उदाह्रियते तैकायनिः। कथयति तत्र कथं विग्रहः कर्तव्यः इति चेत् तिकस्य अपत्यं पुमान्। तत्र तिकशब्दात् अदन्तत्वात् इञ वस्तुतः प्राप्तः भवति, अत इञ, परन्तु तिकस्यापत्यं पुमान् इत्यनेन सूत्रेण फिञ इति प्रत्ययः भवति। तिक फिञ, फिञः फि अवशिष्यते, इञत्वादादिवृद्धिः। तैक फि, फकारस्य आयन्नादेशः तैक आयन् इ, तैक आयनि। ततः ककारोत्तरवर्तीयः अकारः तस्य लोपः भत्वात् तैक आयनि मेलनेन तैकायनि सुप्रत्ययः सस्य ऋत्वे विसर्गे सति तैकायनिः इति रूपं तत्र भवति सिद्धम्। सम्यक्। एवमेव अन्यानि अपि उदाहरणानि एतत् सूत्रगतानि भवन्तः द्रष्टुं शक्नुवन्ति। तत्र यथा अग्रिमः शब्दः तत्र कितव, कितवस्य अपत्यं कैतवायनिः। संज्ञाबालशिखा इति समस्तपदमपि पठितमस्ति। तर्हि किं स्वारस्यं स्यात्? तर्हि संज्ञाबालशिखानाम् अपत्यम् इति वा तत्र वक्तव्यं वा? तर्हि संज्ञाबालशिखायनिः इति रूपं वक्तव्यं। पृथक् पृथक् अपि एते त्रयः शब्दाः दृश्यन्ते। तर्हि संज्ञायाः अपत्यं सांज्ञायनिः, बालायाः अपत्यं बालायनिः, शिखायाः अपत्यं शैखायनिः, उरसः अपत्यं औरसायनिः। एवं खलु? ततः शाट्यशब्दोऽपि वर्तते। शाट्यस्य अपत्यं शाट्यायनिः, सैन्धवस्य अपत्यं सैन्धवायनिः, यमुन्दस्य यामुन्दायनिः, रूप्यस्य रौप्यायनिः, ग्राम्यस्य ग्राम्यायनिः, नीलस्य नैलायनिः, अमित्रस्य आमित्रायणिः अणत्वं भविष्यति, गोकक्षस्य गौकक्षायणिः, कुरु इत्यस्य अपत्यं कौर्वायनिः, कौरवायनिः। तत्र गुणः अवादेशश्च। अतः अत्रापि अवधानं कर्तव्यं। कुरुशब्दः बहुत्र पठितः वर्तते। एवमेव अन्येभ्यः अपि तत्र व्यवस्था ज्ञातव्या। एवञ्च
एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अद्यतनपाठे तावत् वयम् एतावन्तमेव विषयम् अत्र स्मः पठन्तः। इतः अग्रिमे पाठे पठिष्यामः। एवञ्च तत्र अपत्याधिकारप्रकरणस्य एषः 37 पाठः सम्पन्नताङ्गतः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रिमे पाठे वयं पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।